वाकलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतधिजातं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं क्षमामण्डले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्दं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं यशो मे गतं दीक्षुदाना प्रतापा जगद्वस्तु सर्वं करे यत्प्रसादात् गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं न भोगेन योगेन वा वाजिराजो न कान्तामुखेनैव वित्तेषु चित्तं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं अरण्येन वा स्वस्य गेहेन कालेन देहे मनो वर्तते वेत्त्वनर्घ्ये गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं अनर्घ्याणि रत्नानि मुक्तानि सम्यक् समालिङ्गता कामिनी यामिनीषु गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं शरीरं स्वरूपं यथा वाकरत्रं यशश्चारुचित्रं धनं मेरुतुल्यं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतधिजातं गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः गुरोरङ्घ्रिपद्मे मनश्चेन लग्नं ततः किं क्षमामण्डले भूपभूपालवृन्दे
स्वामिने